ततस्तैस्वगणैरिष्टैरिन्द्रजित् प्रतिपूजितः युद्धोत्तकृतोत्साहः सङ्ग्रामं सम्प्रपद्यत। श्रीमान् पद्मविशालाक्षो राक्षसाधिपतिसुतः निर्जगाम महातेजा समुद्र इव पर्वणि। सपक्षिराजोपमतुल्यवेगैर्व्याघ्रैश्चतुर्भिः सतु तीक्ष्णदंष्ट्रैः रथं समायुक्तमसह्य वेगः समारुरोहेन्द्रजिदिन्द्रकल्पः। सरति धन्विनां श्रेष्ठः शस्त्रजोऽस्त्रविदाम्बरः रथेनाभियो क्षिप्रं हनूमान् यत्र सोऽभवत्। स तस्य रथनिर्घोषम् त्यास्वनं कार्मुकस्य च निशम्य हरिवीरोऽसौ सम्प्रहृष्टतरोऽभवत्। इन्द्रजिच्चापमादाय शितशल्यांश सायकान् हनुमन्तमभिप्रेत्य जगामरणपण्डितः। तस्मिन् तत संयति जातहर्षे रणाय निर्गच्छति बाणपाणौ। दिशश्च सर्वा कुलशावभूर्मृगाश्च रौद्रा बहुधा विनेदुः। समागतास्तत्र तु नागयक्षा महर्षयश्चक्रचराश्च सिद्धाः। नभः समावृत्य च पक्षिसङ्घा विनेदुरुच्चै परमप्रहृष्टाः। आयान्तं स रथं दृष्ट्वा तोर्णमिन्द्रध्वजं कपिः ननाद च मानादं व्यवर्धत च वेगवान्। इन्द्रजित्स रथं दिव्यम् आश्रितश्चित्रकार्मुकः धनुर्विस्फारयामास तडीदूर्जितनिःस्वनम्। ततः समेतावति तीक्ष्णवेगौ महाबलौ तोरणनिर्विशङ्कौ। कपिश्च रक्षोऽधिपतेस्तनूजः सुरासुरेन्द्राविव बद्धवैरौ। स तस्य वीरस्य महारथस्य धनुष्मतः संयति सम्मतस्य शरप्रवेगं व्यहनत्प्रवृद्ध चचारमार्गे पितुरप्रमेयः। ततः शरणायत तीक्ष्णशल्यान् सुपत्रिन काञ्चन चित्रपुङ्खान्। मुमोच वीरपरवीरहन्ता सुसन्ततान् वज्रसमानवेगान्। ततः स तत्स्यन्दननिःस्वनं च मृदङ्गभेरीपटहस्वनं च विकृष्यमानस्य च कार्मुकस्य निशम्य घोषं पुनरुत्पपात। शराणामन्तरेष्वाशु व्यावर्तत महाकविः। हरेस्तस्याभिलक्ष्यस्य मोक्षयं लक्ष्यसङ्ग्रहम्
शराणामग्रतस्तस्य पुनत्समभिवर्तत प्रसार्य हस्तौ हनुमान् उत्पपातानिलात्मजः तावुभौ वेगसम्पन्नौ रणकर्म विशारदौ सर्वभूतमनोग्राही चक्रतुर्युद्धमुत्तमम् हनुमतो वेदनराक्षसोऽन्तरम् न मारुतेस्तस्य महात्मनोऽन्तरम् परस्परं निर्विषहौ बभूवतुः समेत्यतो देवसमानविक्रमौ